Can I start? Yes, Prabhuji, Hare Krishna. क्योंकि बहुत जल्दी आ गया है इधर लाइव, so I was doubtful whether I should start. Anyway, ओम नमो भगवते वासुदेवाय. Om Namo Bhagavate Vasudevaya. We are learning important verses from Srimad Bhagavatam. We are in the third canto. Today we will chant from 25th chapter, 20th shloka onwards. So repeat after me. Prasangam Prasangam ajaram Ajaram pasham Pasham atmanaha Atmanaha kavayaha Kavayaha viduhu Viduhu saha eva sadhushu Sadhushu kritaha Kritaha mokshadvaram Mokshadvaram apavritam. Apavritam Prasangam ajaram pasham Prasangam Ajaram Pasham atmanak kavayo viduhu Atmana Kavayo Viduhu sayeva sadhushu kritaha mokshadvaram apavritam. Mokshadvaram Prasangam ajaram pasham atmanak kavayo viduhu Prasangam Ajaram Pasham Kavayo Viduhu sayeva sadhushu kritaha mokshadvaram apavritam. Purashlok. Prasangam ajaram pasham atmanak kavayo viduhu sayeva sadhushu kritaha mokshadvaram apavritam. Prasangam Ajaram Pasham Translation. Every learned man knows very well that attachment for the material is the greatest entanglement of the spirit soul. But that same attachment, when applied to the self-realized devotees, opens the door of liberation. Tune में सीखेंगे line by line. Prasangam ajaram pasham Prasangam Prasangam ajaram pasham Atmanak kavayo viduhu Atmanak kavayo viduhu Sayeva sadhushu kritaha Sayeva sadhushu kritaha Mokshadvaram apavritam Mokshadvaram apavritam दो लाइन.
प्रसंगम अजरं पाशं आत्मनः कवयो विदुः प्रसंगमजरं पाशं आत्मनः कवयो विदुः प्रसंगम अजरं पाशं आत्मनः कवयो विदुः प्रसंगमजरं पाशं आत्मनः कवयो विदुः स एव साधुषु कृतः मोक्षद्वारमपावृतम् स एव साधुषु कृतः मोक्षद्वारम् अपावृतम् स एव साधुषु कृतः मोक्षद्वारम् अपावृतम् पूरा श्लोक प्रसंगम अजरं पाशं आत्मनः कवयो विदुः स एव साधुषु कृतः मोक्षद्वारम् अपावृतम् प्रसंगम अजरं पाशं आत्मनः कवयो विदुः स एव साधुषु मोक्षद्वारमपावृतम् प्रसंगम अजरं पाशं आत्मनः कवयो विदुः स एव साधुषु कृतः मोक्षद्वारम् अपावृतम् प्रसंगम अजरं पाशं कवयो विदुः नेक्स्ट श्लोका 3.25.21 तितिक्षवः कारुणिकः सुहृदः सर्वदेहिनां अजातशत्रवः शान्ताः साधवः साधुभूषणाः लाइन बाय लाइन तितिक्षव कारुणिकाः सुहृद सर्वदेहिनां अजातशत्रव शान्ताः साधव साधुभूषणाः लाइन बाय लाइन 2 lines at a time, sorry. तितिक्षव कारुणिकाः सुहृद सर्वदेहिनां अजातशत्रव शान्ताः साधव साधुभूषणाः पूरा श्लोक तितिक्षव कारुणिकाः सुहृद सर्वदेहिनां अजातशत्रव शान्ताः साधव साधुभूषणाः
तितिक्षवकारुणिकाः हृदयसर्वदेहिनां अजातशत्रुवः साधवसद्भूषणाः. Translation. The symptoms of a sadhu are that he is tolerant, merciful, and friendly to all the living entities. He has no enemy. He is peaceful. He abides by the scriptures, and all his characteristics are sublime. Let us learn in the tune line by line. तितिक्षवकारुणिकाः तितिक्षवकारुणिकाः सुहृद सर्वदेहिनां सुहृद सर्वदेहिनां अजातशत्रव शान्ताः अजातशत्रव शान्ताः साधव साधुभूषणाः साधव साधुभूषणाः तितिक्षवकारुणिकाः सुहृद सर्वदेहिनां तितिक्षवकारुणिकाः सुहृद सर्वदेहिनां अजातशत्रव शान्ताः साधव साधुभूषणाः अजातशत्रव शान्ताः साधव साधुभूषणाः अजासत्रुतः शान्तसात् साधुभूषणम्. श्लोक तितिक्षवकारुणिकाः सुहृद सर्वदेहिनाम् अजातशत्रव शान्ताः साधव साधुभूषणाः तितिक्षवकारुणिकाः सुहृद सर्वदेहिनाम् अजातशत्रव शान्ताः साधव साधुभूषणाः Next verse. Verse number 3.25.23. Mat ashrayaha
आश्रयाः कथाः कथाः पृष्टाः शृण्वन्ति शृण्वन्ति कथयन्ति च कथयन्ति च तपन्ति तपन्ति विविधाः विविधाः तापाः तापाः न एतान् न एतान् मद्गत मद्गत चेतसः चेतसः मद् आश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः नैतान् मद्गतचेतसः मद् आश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च कथयन्ति च तपन्ति विविधास्तापाः नैतान् मद्गतचेतसः पूरा श्लोक मद् आश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः नैतान् मद्गतचेतसः ಟ್ರಾನ್ಸ್ಲೇಷನ್ ಅದು ಹಿಂಡಿ ಬಿಡಿ ಧೂಳೆಲ್ಲ ಇರುತ್ತಲ್ಲ ಮತ್ತೆ ಅದನ್ನ ಒರೆಸ್ಕೊಂಡ್ಬಿಡ್ತೀರಾ some people are talking and scroll has to be done for the screen. Is anybody scrolling further for the translation? Any issues in scrolling? It is available, Prabhuji. Engage. The screen. नहीं अच्छा मुझे नहीं आया था anyway. Engage constantly in chanting and hearing about me, the Supreme Personality of Godhead. The sadhus do not suffer from material miseries because they are always filled with thoughts of my pastimes and activities. Let us learn the shloka line by line in the tune. मद् आश्रया कथा मृष्टाः मद् आश्रया कथा मृष्टाः शृण्वन्ति कथयन्ति च शृण्वन्ति कथयन्ति च शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः तपन्ति विविधास्तापाः तपन्ति विविधास्तापाः तपन्ति विविधास्तापाः
नैतान्मद्गतचेतसः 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 मद्आश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च मदाश्रया शृण्वन्ति कथयन्ति च मद्आश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च मदाश्रया कथयन्ति च तपन्ति विविधास्तापाः नैतान्मद्गतचेतसः तपन्ति तपन्ति विविधास्तापाः नैतान्मद्गतचेतसः श्लोक मद्आश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः नैतान्मद्गतचेतसः One more time. मद्आश्रया कथामृष्टाः कथा शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः नैतान्मद्गतचेतसः मदाश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः verse I think is bigger one. Let me just check. Anyway, if we cannot complete, we will continue in the next week also. So 3.25.25. Satam prasangat mama virya संविदः भवन्ति कृत कर्ण रस अयनाः कथाः तत् जोषणात् आशु अपवर्ग वर्त्मनि श्रद्धा रतिः भक्तिः अनुक्रमिष्यति लाइन बाय लाइन सतां प्रसंगान् मम वीर्य संविदः इच लाइन 2 बार करेंगे। सतां प्रसंगान् मम वीर्य संविदः भवन्ति हृत् कर्णरसायना
कथाः भवन्ति हृत्कर्णरसायनः कथाः भवन्ति हृत्कर्णरसायना कथाः भवन्ति हृत्कर्णरसायनः कथाः तज्जोषणात् स्वपवर्गवर्त्मनि वर्तमनि थोड़ा मिस्टेक हो गया, नोट इट। तज्जोषणात् आश्पवर्ग वर्त्मनि तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिर् अनुक्रमिष्यति श्रद्धारतिर्भक्तिर् अनुक्रमिष्यति दो लाइन। सतां प्रसंगान् मम वीर्य संविदः भवन्ति हृत्कर्णरसायना कथाः सतां प्रसंगान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायनः कथाः तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति पूरा श्लोक। सतां प्रसंगान् मम वीर्य संविदः भवन्ति हृत्कर्णरसायना कथाः तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिर् अनुक्रमिष्यति सतां प्रसंगान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायनः कथाः Translation. In the association of pure devotees, discussion of the personality of God is very satisfying to the ear and heart. Cultivating not, one gradually becomes advanced on the path of liberation, and thereafter Hare Krishna, for whatever reason, my Zoom got restarted. So I am reading the meaning once again. In the association of pure devotees, discussion of the pastimes and activities of the Supreme Personality of Godhead is very pleasing and satisfying to the ear and the heart. By cultivating such knowledge, one gradually becomes advanced on the path of liberation, and thereafter he is freed and his attraction becomes fixed. Then real devotion and devotional service begin. Let us learn line by line in the tune. This is in Trishtup Chandas, the other tune of Bhagavad Gita. Satam prasangan mama virya samvidaha
सतां प्रसङ्गान् मम वीर्यसंविदः सतां प्रसङ्गान् मम वीर्यसंविदः सतां प्रसङ्गान् भवन्ति हृत्कर्णरसायना कथाः भवन्ति हृत्कर्णरसायना कथाः जोषणात् आश्वपवर्गवर्त्मनि तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति श्रद्धारतिर्भक्तिरनुक्रमिष्यति दो लाइन सतां प्रसङ्गान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायना कथाः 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 तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति पुरश्लोक सतां प्रसङ्गान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायना कथाः तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति सतां प्रसङ्गान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायना कथाः One more time. सतां प्रसङ्गान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायना कथाः तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा. जस्ट लिसन. Three 25.20 The Glories of Devotional Service, Chapter 25. Prasangam ajaram pasham
आत्मनः कवयो विदुः स एव साधुषु कृतः मोक्षद्वारमपावृतम् 3.25.21 ते क्षवकारुणिकाः सुहृद सर्वदेहिनाम् अजातशत्रव शान्ताः साधव साधुभूषणाः 3.25.23 मद्आश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः नैतान्मद्गतचेतसः 3.25.25 सतां प्रसंगान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायना कथाः तज्जोषणात् आश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति रिपीट आफ्टर हरे कृष्णा कृष्ण हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम हरे राम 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 हरे हरे राम राम हरे हरे